इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचको युवराज भट्टराई। आदौ मुख्य वार्ताः। प्रधानमंत्री श्री नरेन्द्र मोदी अद्य तृतीय ग्लोबल साउथ वर्चुअल समिट इति सम्मेलनस्य औद्घाटनिके वक्तव्ये वैश्विक दक्षिण देशानां आह्वानम् अकरोत् यत् ते सम्भूय कार्याचरणपूर्वकं परस्परं साहाय्यकी भूताः भवन्तु। केन्द्रीय स्वास्थ्य मंत्रालयेन प्रोक्तं यत् देशे अद्यावधि मंकी पॉक्स इति संक्रमण रोगस्य किमपि प्रकरणं नास्ति, अभिज्ञातं प्रकटितं च। अंतर्राष्ट्रीय पृथ्वी विज्ञान ओलंपियाड प्रतिस्पर्धायां भारतीय छात्र दलेन त्रीणि स्वर्ण पदकानि, द्वे रजत पदके, त्रीणि कांस्य पदकानि च विजितानि। अपि च पेरिस पैरा ओलंपिक इत्यस्य उद्घाटन समारोहे टोक्यो पैरा ओलंपिकस्य स्वर्ण पदक विजेता सुमित अंतिलः अथ च शॉटपुट इति क्रीडायाः तारिका भाग्यश्री जाधवः च भारतीय दलस्य ध्वजवाहकौ भवितारौ। अथ वार्ताः विस्तरेण। प्रधानमंत्री श्री नरेन्द्र मोदी अद्य तृतीय ग्लोबल साउथ वर्चुअल समिट इति सम्मेलनस्य औद्घाटनिके वक्तव्ये वैश्विक दक्षिण देशानां आह्वानम् अकरोत् यत् ते सम्भूय कार्याचरणपूर्वकं परस्परं साहाय्यकी भूताः भवन्तु। प्रधानमन्त्रिणा वर्तमान वैश्विक वातावरणे अनिश्चिततानां, समाह्वानानां, समस्यानां च विषये अपि चिन्ता प्रकटीकृता। अमुना भणितं यत् विश्वम् अधुना यावत् कोविड दुष्प्रभावात् पूर्णतो दृशा नैव सुरक्षितं समुद्धृतं च अस्ति। अथ च अनेन साकमेव संघर्षस्य परिस्थितिश्चापि वैश्विक दक्षिण देशानां विकासयात्रायां महत्वपूर्ण समाह्वानम् उत्पादयति। श्री मोदिना प्रोदितं यत् इमे देशाः जलवायु परिवर्तनं समेत्य स्वास्थ्यं, भोजनं, ऊर्जापूर्तिः, सुरक्षा चेति समाह्वानानामपि सामुख्यं कुर्वन्तो वर्तन्ते। प्रधानमन्त्रिणा आश्वासितं यत् भारतं निजानुभवैः सामर्थ्येन च वैश्विक दक्षिणस्य समेषामपि देशानां सहायतार्थं सर्वदा समुद्यतमस्ति। अमुना प्रोदीरितं यत् सद्यस्तनेषु वर्षेषु आधारिक संरचनाः, अंकीय व्यवस्थापनं, ऊर्जा सम्पर्क समेधनं चेति माध्यमैः वैश्विक दक्षिण सहयोग समावलम्बनम् एधितमस्ति। श्री मोदिना प्रतिपादितं यत् मिशन लाइफ इत्यभियानान्तर्गतं नवदिल्ली केवलं भारते एव नैव प्रत्युत मित्र देशानां गृहाणां छदिषु अपि सौरोर्जोत्पादनं, नवीकरणीय ऊर्जा समुत्पादनञ्च प्राथम्येन समाचरति। भाषणस्य अवसाने श्री मोदिना प्रत्यपादि यत् अद्यतन चर्चाभिः सम्भूय युगपदेव अग्रे वर्धनस्य मार्गः प्रशस्तीभूतः अस्ति। अमुना आशास्तं यत् एषः सामूहिको विमर्शः वैश्विक दक्षिण देशैः निर्धारित लक्ष्याणां प्राप्तये विहितान् प्रयासान् सफली करिष्यति। केन्द्रीय स्वास्थ्य मंत्रालयेन प्रोक्तं यत् देशे अद्यावधि मंकीपॉक्स इति संक्रमण रोगस्य किमपि प्रकरणं नास्ति, अभिज्ञातं प्रकटितं च। विश्व स्वास्थ्य संघटनेन मंकीपॉक्स इति संक्रमणम् आलक्ष्य अंतर्राष्ट्रीय स्तरे चिंता प्रकाशन पूर्वकं समग्रे विश्वे जन स्वास्थ्य सुरक्षा दिशा स्वास्थ्य आपतकालस्य घोषणा विहितास्ति। केन्द्रीय स्वास्थ्य मंत्रिणा जेपी नड्डा वर्येण अद्य नवदिल्ल्यां एकस्मिन् उपवेशने अस्य संक्रमण रोगस्य संक्रमण प्रसारं निवारयितुं, नियन्त्रयितुं च अनेक उपायानां प्रवर्तनस्य निर्णयो विहितः। कोलकातायाम् आरजी कर राजकीय चिकित्सालये एकस्याः महिला चिकित्सिकायाः दुष्कर्मानन्तरं बर्बररीत्या विहितहत्यायाः विरोधे भारतीय चिकित्सा संघेन अद्य चतुर्विंशतिः होरा यावत् देशव्यापी कार्यविरामस्य आह्वानं कृतमस्ति। IMA इति संघेन अद्य प्रातः 6 वादने OPD सहिताः अन्याश्चापि चिकित्सा सेवाः पिधातुं सर्वे चिकित्सकाः समाकारिताः आसन्। संघटनेन विषयेस्मिन् सजवं न्यायाभियाच्ञापूर्वकं स्वास्थ्यकर्मकराणां सुरक्षार्थं केन्द्रीय कठोर विधिः अभियाचितो वर्तते। संघटनस्य अभियाचनां निध्याय अस्मिन् कर्मविरामे प्रशासनेतर क्षेत्राणां चिकित्सकाः अपि सहभूताः सन्ति। अनेन कर्म विरामाचरणेन बिहारे स्वास्थ्य सौविध्यं भृशं दुष्प्रभावितं जातमस्ति। राज्ये चिकित्सा महाविद्यालयस्य कनिष्ठाः वरिष्ठाश्च चिकित्सकाः कार्यस्थलेषु एव कर्म विरामान्दोलने निरताः सन्ति।
अत्रांतरे केन्द्रीय स्वास्थ्य मन्त्रालयेन आन्दोलनरताः चिकित्सकाः आश्वासिताः यत् सर्वकारः तेषां सुरक्षायै पूर्णतोदृशा यथाशक्यं कार्यं करिष्यति। अथ च मन्त्रालयेन चिकित्सकाः अध्यर्थिताः यत् ते जनानां स्वास्थ्यदृशा निजम् आन्दोलनं समाप्य पुनः कर्मरता भवेयुः। संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन AIR चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। चीन देशस्य पेचिंग नगरे समायोजितायां सप्तदश्याम् अन्ताराष्ट्रिय पृथ्वी विज्ञान ओलंपियाड प्रतिस्पर्धायां भारतीय छात्र दलेन त्रीणि स्वर्ण पदकानि, द्वे रजत पदके, त्रीणि कांस्य पदकानि च विजितानि। ओलंपियाड प्रतिस्पर्धायाः आयोजनम् अगस्त मासस्य अष्टमीतः षोडशीं यावत् अजायत। पृथ्वी विज्ञान राज्यमंत्री डॉक्टर जितेन्द्र सिंह भारतीय छात्राणां विजयम् अभिलक्ष्य समग्र दलाय मंगलवचोभिः वर्धापनानि अयच्छत्, सममेव प्रसन्नताम् अपि अभिव्यक्तवान्। विदेशमंत्री डॉक्टर एस जयशंकरः वैश्विक दक्षिण देशान् एक कुटुम्बत्वेन कार्यं कर्तुम् अध्यर्थयत्, येन अल्पमूल्ययुक्त वित्तपोषणधारा प्रौद्योगिकी च सुतरां प्रवाहिता स्यात्। तृतीय वैश्विक दक्षिण देश सम्मेलनस्य विदेशमन्त्रीणां सत्रे सम्भाषमाणः डॉक्टर जयशंकरः प्रावोचत् यत् एतेषु देशेषु परितः जायमानानां भूरि संघर्षाणां, आपीडानां, अन्यासां समस्यानां च विशेषः प्रभावो जाजायते। अमुना अस्य सम्मेलनस्य उद्देश्यः एतेषां देशानां हितकार्याणां परिभाषीकरणम् अस्ति इति प्रतिपादितम्। कर्णाटकस्य राज्यपालेन श्री थावरचंद्र गहलोतेन अद्य मैसूरु पौर विकास प्राधिकरणस्य भूमि आवंटन प्रवंचना प्रकरणे मुख्यमंत्रिणं सिद्धरमैया वर्यं विरुद्ध्य प्रकरण चालनस्य अनुमतिः प्रदत्ता। एषा अनुमतिः टीजे अब्राहनस्य, प्रदीपस्य, स्नेहमयी कृष्णस्य च याचिकाः सन्दृभ्य प्रदत्ता वर्तते। याचिकासु प्रोक्तमस्ति यत् सिद्धारमैया वर्येण निजाधिकारणां दुरुपयोग पुरस्सरं मैसूरु पौर विकास प्राधिकरणस्य भूमिः निज निकटस्थेभ्यः कौटुम्बिकेभ्यः जनेभ्यः आवंटिता इति। अथ च मुख्यमंत्रिणी इदमपि आरोप्यते यत् तेन त्रयोदशोत्तर द्विसहस्रतमवर्षीये नैर्वाचनिके विवरणपत्रके एतासां सम्पत्तीनां विवरणम् अपि नैव प्रदत्तम् इति। अद्य मलयालीय नववर्षस्य प्रथमः दिवसः वर्तते। मलयालीय पञ्चाङ्गे नववर्षस्य प्रथमः मासः चेङ्गम् इत्युच्यते। अवसरेऽस्मिन् आराज्ये पारम्परिक अनुष्ठानेन जनाः नववर्षस्य चेङ्गम मासस्य स्वागतं कुर्वन्ति। संविधानस्य 77-300 धारायाः निरसनानन्तरं जम्मूकश्मीरे ऐदं प्राथम्येन विधानसभा निर्वाचनं त्रिषु चरणेषु भविष्यति मतदानम्। जम्मूकश्मीरे 77-300 धारायाः अपाकरणस्य पश्चात् आयोक्ष्यमाणं प्रथमं विधानसभा निर्वाचनं त्रिषु चरणेषु सितम्बर मासस्य 18, 25 तथा अक्टूबर प्रथमायां च भविष्यति। तत्रैव हरियाणायां विधानसभा निर्वाचनं एकस्मिन्नेव चरणे अक्टूबर प्रथमायां भविष्यति। उभयत्रापि मतगणना अक्टूबर चतुर्थ्यां भविष्यति। मुख्य निर्वाचनायुक्तः राजीव कुमारः, निर्वाचनायुक्तः ज्ञानेश कुमारः, डॉक्टर सुखवीर सिंह संधु च एकस्मिन् वार्ताहर सम्मेलने जम्मू कश्मीरस्य बहुप्रतीक्षितानां निर्वाचनानां तिथीन् घोषितवन्तः। श्री कुमारः प्रत्यपादयत् यत् 90-सदस्यीय जम्मू कश्मीर विधानसभा निर्वाचनस्य प्रथमे चरणे 24 आसनानां कृते अधिसूचना अमरनाथ तीर्थयात्रायाः सम्पन्नतायाः पश्चात् अपरे दिने करिष्यते। पेरिस पेरालिम्पिक इत्यस्य उद्घाटन समारोहे टोक्यो पेराओलम्पिकस्य स्वर्ण पदक विजेता सुमित अंतिलः अथ च शॉटपुट इति क्रीडायाः तारिका भाग्यश्री जाधवः च भारतीय दलस्य ध्वजवाहकौ भवितारौ। अवधेयं यत् पेराओलम्पिक क्रीडा अगस्त मासस्य 28 दिनाङ्कात् आरभ्य सितम्बर मासस्य 8 यावत् भविष्यति। एतासु क्रीडासु 84 क्रीडकाः भारतं प्रति निधास्यन्ति। एते वार्ताः।